शिवाय नमः। पूजयामि। पञ्चलोकपालेभ्यो नमः। पूजयामि। दशदिगपालेभ्यो नमः। पूजयामि। क्षेत्रपालेभ्यो नमः। चतुष्षष्टि योगिन्यै नमः। पूजयामि। हाँ, और जी गुरु महाराज को बोलना चाहिए ओम श्री गुरु बाबा। गुरु बचाओ जो तस्वीर से। हाँ, सर्वेभ्यो देवीभ्यो नमः। पूजयामि। सर्वेभ्यो ब्रह्मेभ्यो नमः। पूजयामि। श्री दीपक देवताभ्यो नमः। पूजयामि। श्री कमल देवताभ्यो नमः। पूजयामि। स्थान देवताभ्यो नमः। पूजयामि। हाँ, श्री लक्ष्मी नमः। पूजयामि। सरस्वती नमः। पूजयामि। हाँ, सर्वेभ्यो देवीभ्यो नमः। पूजयामि। आवाहित समस्त देवी देवताभ्यो नमः। स्थान के सभी विराजमान देवताभ्यो नमः। पूजयामि। और आवाहित समस्त देवी देवताभ्यो नमः। पूजयामि। सर्व देवता।